सरस्वती द्वादशनामस्तोत्रं सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं सारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तमष्टमं ब्रह्मचारिणी नवमं बुद्धिधात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सामी वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती इति श्रीसरस्वती द्वादशनामस्तोत्रं सम्पो